मृत्योर्वत्याय हन्तवेतान्यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानाङ्ग्रन्दरजरद्रामाभिजान्तकः तेनान्येनाप्यायुष्मानमो रुद्राय वैष्णवे मृत्युरमे बाहे जदाजवां वं शान्तिः दहनापवतो दहना भ्रक्तो दह वीर्यं करवावहे तेजस्विनावदे तपस्तवा विद्विषावहे ओम शान्तिः वेदान्यज्ञस्य मायया सर्वानवजामहे उच्चवे स्वाहा प्राणानाम् ग्रन्थिरजरुद्रामावजान्तकः तेनान्येनाप्यायुष्मा नमो रुद्राय विष्णवे मृत्युरमे बाहि ओम शान्तिः दहना भवतु दानाव्रक्तो वीर्यङ्गरवामहे तेजस्वहन्तवेदान्यज्ञस्य मायया सर्वाजामहे उच्चवे स्वाहा ॐ शान्तिः मायां दहना भवतो दहनाव्रक्तो वीर्यङ्गरवामहे तेजस्विनावदे तमस्तमावद्विषामहे ॐ शान्तिः दुर्गां देवीं चरणमहं प्रपद्ये शतरशतयर्वग्ने सम्मरक्ष्यमुष्टिमुद्वे बहुलानुर्वे भवालोकाय तनया हिम्याविश्वान्नो दुर्गः यादवेदस्मिन् सन्नत्याय हन्तवेतान्यज्ञस्य माय्यासरयामुच्चवे स्वाहा प्राणानाङ्ग्रजरद्रामावजान्तकः येनान्येनाप्यायुष्मानमो रुद्राय विष्णवे मृत्युरमे बाहिदाशुवम् ॐ शान्तिः दहना भवतु सहनावृक्तयो नरसि वेदोड्वतयो नरसि स्योनामाशीदाशुषदामाशीदामात्वा हिंसेतमाहिंसे निशिशातद्वृतव्रतवर्णः पस्या आस्वा साम्रा आद्याय शुक्रतः देवश्चत्वारि पदप्रजवेस्पुनो आर्वाहभ्याम् पूष्णोत्ताभ्याम् सरस्वत्ये वाचो यन्त्र